नमो नमः। इदं मैत्री संस्कृता संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमन्त्रिणा नरेन्द्र मोदिना ह्यः अवधानं दत्तं यत् भारतस्य द्रुतगत्या परिवर्त्यमानानां आकांक्षाणां कृते न केवलं कार्यसाधकस्य प्रत्युत नागरिक केन्द्रितस्य प्रशासनिक प्रतिरूपस्य आवश्यकता वर्तते इति प्रधानमन्त्री ऐषमः कर्मयोगी साधना सप्ताह इत्याख्ये सम्बोधने परे दृश्याङ्कन सम्बद्धे सन्देशे एतत् सर्वमपि उक्तवान्। जीवनस्य सुगमतायाः गुणवत्तायाः च परिष्कारः शासनस्य प्राथमिकः केन्द्रबिन्दुः भवेत् इत्यपि प्रधानमन्त्री न्यगदत्। प्रौद्योगिक्याः महत्त्वं प्रतिपादयन् प्रधानमन्त्री विगत 11 वर्षेषु शासनस्य सेवा वितरणस्य अर्थव्यवस्थायाः अथ प्रशासकीय कार्येषु प्रौद्योगिक्याः गहन एकीकरणं प्रति सर्वान् इंगितवान्। अवधातव्यम् अस्ति यत् अद्य प्रभृति एकसप्ताहाभ्यन्तरे कर्मयोगी साधना सप्ताह इत्याख्यः कार्यक्रमः आरब्धः। कार्मिक प्रशिक्षण विभागेन क्षमता निर्माण आयोगेन कर्मयोगी भारतेन च सामूहिक रूपेण अयं कार्यक्रमः आयोज्यते। अस्य कार्यक्रमस्य उद्देश्यं सम्पूर्णे देशे नागरिक सेवायां क्षमतायाः निष्पादनस्य कार्यक्षमतायाः च निर्माणम् इति। पश्चिम एशिया संघर्ष मध्ये जायमानस्य वैश्विक शोधित तैलस्य आपूर्तौ समगतायां बाधायां प्रशासनेन जून मासस्य 30 दिनाङ्कपर्यन्तं प्रमुखेषु पेट्रो रसायन उत्पादेषु सीमा शुल्कं विमोचितम्। वित्त मन्त्रालयः संसूचितः यत् देशीय उद्योगेषु आवश्यक पेट्रो रसायनानाम् उपलब्धतां सुनिश्चितुम् अस्थायी उपायरूपेण एषः उपायः स्वीकृतः अस्ति। एतेन सम्बद्ध क्षेत्रेषु व्ययस्य भारः न्यूनीभवति, आपूर्तिः स्थिरीभवति, उपभोक्तृभ्यः आश्वस्तिः च प्राप्यते इति मन्त्रालयः अवदत्। विगते वित्तीय वर्षे भारतस्य रक्षा निर्यातः 24,438 कोटि रूप्यकाणाम् ऐतिहासिकं स्तरं प्राप्तवान्। एषा वृद्धिः गत वर्षस्य तुलनायां 62.66% अधिका अस्ति। रक्षा मन्त्रालयानुसारम् अस्यां सफलतायां सार्वजनिक क्षेत्रस्य उपक्रमाणां सहभागिता 55.84% तथा च सर्वकारीयेतर क्षेत्रस्य योगदानं 45.16% वर्तते। पश्चिम बंगाल राज्यस्य मालदा मंडले विशेष गहन पुनरीक्षण कार्ये संलग्नानां 7 न्यायिक अधिकारिणां बन्धकरूपेण निरोधस्य घटना निन्दनीया इति सर्वोच्च न्यायालयः अघोषयत्। न्यायालयः अस्याः घटनायाः स्वतः संज्ञानं स्वीकृत्य राज्य प्रशासनस्य तीव्राम् आलोचनां कृतवान्। मुख्य न्यायाधीशस्य सूर्यकान्तस्य नेतृत्वे पीठानेन राज्यस्य मुख्य सचिवः आरक्षि महानिर्देशकः च आगामि 6 दिनाङ्के आभासीय माध्यमेन उपस्थितये आदिष्टाः। पश्चिम बंगालस्य विधानसभा निर्वाचनाय द्वितीय चरणस्य नामाङ्कन प्रक्रिया अधिसूचनया आरब्धा। अस्मिन् चरणे अस्मिन् मासे 21 दिनाङ्के 240 निर्वाचन क्षेत्रेषु मतदानं भविष्यति। संसदीय कार्यमन्त्री किरेन रिजिजू महोदयः राज्यसभाम् असूचयत् यत् महिला आरक्षण विधेयकस्य उपरि सविस्तरं चर्चायै संसदः कार्यचरणं ह्यः आरभ्य स्थगिता भविष्यति। सममेव सप्ताहद्वयं त्रयस्य अनन्तरं पुनः प्रारप्स्यते। कांग्रेस दलस्य जयराम रमेश महोदयस्य प्रश्नस्य उत्तरं यच्छन् रिजिजू महोदयः उक्तवान् यत् सर्वकारेण अस्मिन् विषये 80% दलेभ्यः अधिकैः सह परामर्शः कृतः। तेन एतदपि स्पष्टीकृतं यत् सर्वकारः किमपि स्वयमेव निर्णयं न स्वीकरोति, अपि तु सर्वेषां दलानां साहाय्येन सर्वसम्मतिं निर्मातुं प्रयत्नं करोति इति वार्ताः। धन्यवादाः।